प्रविशतु वैयाकरणमुखं पुनरपि वहता जनमनसि पुत्रसहस्रं समुद्धृतं स्यात्। पुत्रसहस्रं समुद्धृतं स्यात् यन्तु च जन्म विकारा। धीर भगीरथ वंशोऽस्माकं धीर भगीरथ वंशोऽस्माकं वयं तु प्लितनिरधारा वयं तु प्लितनिरधारा। ग्रामं ग्रामं गच्छाम संस्कृतशिक्षां यच्छाम। ग्रामं ग्रामं गच्छाम संस्कृतशिक्षां यच्छाम। सर्वेषामपि तृप्तिहितार्थम् सर्वेषामपि तृप्तिहितार्थं स्वक्लेशं नहि गणयेम। कृते प्रयत्ने किं न लभेत कृते प्रयत्ने किं न लभेत एवं शान्ति विचार। धीर भगीरथ वंशोऽस्माकं धीर भगीरथ वंशोऽस्माकं वयं तु कृतनिरधारा वयं तु कृतनिरधारा। या माता स संस्कृतमूला यस्य व्याप्तिः सुविशाला। या माता संस्कृतिमूला यस्य व्याप्तिः सुविशाला। वाङ्मयरूपा सा भवतु लसति चिरं तु वाङ्माला। वाङ्मयरूपा सा भवतु लसति चिरं सा वाङ्माला। सुरवाणी जनवाणीं कर्तुम् सुरवाणी जनवाणीं कर्तुं यतामहे कृतिशूरा। धीर भगीरथ वंशोऽस्माकं धीर भगीरथ वंशोऽस्माकं वयं तु कृतनिरधारा वयं तु कृतनिरधारा। अवलितलं पुनरवतीर्णा स्यात् संस्कृतगङ्गाधारा। धीर भगीरथ वंशोऽस्माकं धीर भगीरथ वंशोऽस्माकं वयं तु कृतनिरधारा वयं तु कृतनिरधारा। समीचीनम्। अस्तु, संख्यां वदन्ति वा? संख्यावाचनं कुर्मः मिलित्वा। कः वदति? एकं द्वे इति रामप्रसाद पन्थी महोदय वदति वा? हजुर, नमो नमः गुरु। नमो नमः पन्थीजी, वदतु। संख्यावाचनं करोतु भवान्। एक द्वे त्रीणि चत्वारि पञ्च षट् षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चोदश षोडश सप्तदश अष्टादश एकोनविंशो विंश एकविंश द्वाविंश त्रयोविंश चतुर्विंश षट्विंश। तपाईले अर्कै फर्मेट ल्याउनु भयो त प्रभु। चतुर्विंशतिः पञ्चविंशतिः षड्विंशतिः तत् लिखितं नास्ति वा? लेखनं न कृतवन्तः। सप्तविंशतिः सप्तविंशतिः नवविंशतिः नवविंशतिः त्रिंशत् एकत्रिंशत् त्रयस्त्रिंशत् त्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् अष्टत्रिंशत् नवत्रिंशत् चत्वारिंशत् एकचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत् एकपञ्चाशत् द्विपञ्चाशत् त्रिपञ्चाशत् चतुःपञ्चाशत् पञ्चपञ्चाशत् षट्पञ्चाशत्
सप्तपञ्चाशत् अष्टपञ्चाशत् नवपञ्चाशत् षट्पञ्चाशत् षष्टिः षष्टिः एकषष्टिः द्विषष्टिः द्विषष्टिः त्रिषष्टिः त्रिषष्टिः चतुष्षष्टिः चतुष्षष्टिः पञ्चषष्टिः षट्षष्टिः सप्तषष्टिः अष्टषष्टिः नवषष्टिः सप्ततिः सप्ततिः एकसप्ततिः द्विसप्ततिः त्रिसप्ततिः चतुष्सप्ततिः पञ्चषट्सप्ततिः सप्तसप्ततिः अष्टसप्ततिः नवसप्ततिः अशीतिः एकाशीतिः उभयाशीतिः त्रयाशीतिः चतुराशीतिः पञ्चाशीतिः षडाशीतिः सप्ताशीतिः अष्टाशीतिः नवाशीतिः नवतिः एकनवतिः द्विनवतिः त्रिनवतिः चतुर्नवतिः पञ्चनवतिः षड्नवतिः सप्तनवतिः अष्टनवतिः नवनवतिः शतम् शतं विहाय भोक्तव्यं कोटिं त्यक्त्वा हरिं भजेत्। अस्तु अस्तु तर्हि कक्षां प्रति प्रविशामः। सर्वे मन्त्रं वदामः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं। संस्कृतमातरं नत्वा अद्यतन नेपाल आंतर्जालिक विद्यालय द्वारा संचालितायां संस्कृत संभाषण कक्षायां भवतां सर्वेषां हार्दं स्वागतं करोमि व्याहरामि अहं भवतां संस्कृत शिक्षकः विमलः। गतदिवसे वयं सप्तमी विभक्तेः अध्ययनं तद्विषये कतिपय प्रारम्भिक प्रास्ताविकरूपेण वयं वाक्यानाम् अभ्यासं कृतवन्तः शब्दरूपाणां च अभ्यासं कृतवन्तः। समीचीनं। तत्र अकारान्तपुल्लिङ्गशब्दानां पर्यङ्का पर्यङ्के शिक्षकः शिक्षके मञ्च मञ्चे तत्र इकारान्तशब्दानाम् अग्नि अग्नौ गुरु गुरौ इकारान्तानाम् एवं रीत्या स्त्रीलिंग दीर्घ इकारांत शब्दानां भगिनी भगिन्यां द्रोणी द्रोण्यां नदी नद्याम् एवं रीत्या वयम् अभ्यासं कृतवन्तः शब्दरूपाणि ज्ञातवन्तः तथा च तेषां शब्दानां यथासम्भवं वाक्याभ्यासम् अपि कृतवन्तः। तत्पश्चात् अद्यतनकक्षायां वयं तस्याः एव सप्तमी विभक्तेः अभ्यासक्रमे किञ्चित् अग्रे वयं गन्तुं सर्वे उद्युक्ताः स्मः। तत्र एकं सुभाषितम् अस्माभिः पठितम् आसीत्। पुस्तकेषु च या विद्या परहस्ते गतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम् इति कृत्वा पुस्तके विद्यमानं यत् या विद्या अस्ति पुस्तके विद्यमाना या विद्या तथा च परहस्ते अन्यस्य हस्ते गतं धनं कार्यकाले प्रयोक्तुं न शक्यते अतः स्वपार्श्वे एव भवेयुः इति वयं तत्र अभ्यासं कृतवन्तः। समीचीनम्। एवं रीत्या तत्र बहुवचनेषु अपि वयं रूपाणि रूपावली अभ्यासं कृतवन्तः। यथा इदानीं गच्छामः अग्रे अभ्यासं कृत्वा कटाः कटः कटौ कटाः कटः भनेको ओछ्याउने कटी म्याट इति वदन्ति। इदानीं चटाई भन्थ्यौँ उहिले हामी स्कुल पढ्दा। हाम्रो 5 सम्म चाहिँ कुर्सी हुँदैन थियो अस्माकं समये भवतां भवति स्म वा। त्यहाँ एउटा ओछ्याउने हुन्थ्यो यस्तो बोराको तत् कटः कटः कटौ कटाः कटाः सन्ति कटेषु बालकाः तिष्ठन्ति कटाहरूमा बालकहरू बस्दछन्। कटेषु कटाहरूमा हो। क्षेत्राणि क्षेत्रेषु क्षेत्रेषु कृषकाः
कार्यं कुर्वन्ति। कृषकाः कुत्र कार्यं कुर्वन्ति? क्षेत्रेषु कार्यं कुर्वन्ति। महिलाः क्षेत्रेषु धान्यं वपन्ति। इदानीम् आषाढमासे किं कुर्वन्ति? महिलाः क्षेत्रेषु धान्यबीजं वपन्ति। समीचीनं? वपन्ति भनेको रोप्दछन्। ग्रामाः ग्रामौ ग्रामाः पुलिङ्ग अकारान्त पुलिङ्ग बहुवचनं यसलाई सप्तमीको बहुवचन बनाउँदा ग्रामाः ग्रामेषु गाउँहरूमा। ग्रामेषु पर्यावरणं स्वच्छं भवति। कुत्र पर्यावरणं स्वच्छं भवति? ग्रामेषु। सप्तमीलाई प्रश्न सोद्धा कुत्र भन्ने है। कुत्र इति अत्र प्रश्न। तस्य उत्तरं ग्रामे ग्रामेषु इति तस्य उत्तरम् आगच्छति। ग्रामेषु पर्यावरणं स्वच्छं भवति। अस्तु। सस्यानि नपुंसकलिङ्गे कस्यापि तथैव। सस्येषु सस्यम भनेको बालीहरू। सस्यम भनेको बाली नालीलाई के भनिन्छ? सस्यम भनिन्छ। सस्यानि। सस्येषु कीटाः भ्रमन्ति। सस्येषु के भ्रमन्ति? कीटाः भ्रमन्ति। कीटाः कुत्र भ्रमन्ति? सस्येषु बालीहरूमा। बालीहरूमा किराहरू घुम्दछन्। मेघाः मेघेषु। मेघाः बादल। मेघाः मेघेषु बादलहरूमा। मेघेषु जलं भवति। जलं कुत्र भवति? मेघेषु भवति। जलं भवति। मन्दिराणि मन्दिरेषु। मन्दिराणि सप्तमीमा मन्दिरेषु। मन्दिरेषु भक्ताः भवन्ति। मन्दिरेषु पुराणं प्रचलति। मन्दिरेषु पुराणं प्रचलति अथवा पुराणानि प्रचलन्ति। मन्दिरेषु किं किं भवन्ति वदन्ति वा? एवं मन्दिरे दीपं प्रज्वलयति। मन्दिरे दीपं प्रज्वलति। मन्दिरे भक्तः ध्यानं करोति। ईश्वरस्तुतिं च करोति। ध्यानं करोति। ईश्वरस्तुतिं च करोति। अस्तु। एवं प्रकारे मन्दिरे शङ्खनादः भवति। मन्दिरेषु शङ्खनादः भवति। शङ्खनादः भवति। समीचीनम्। अस्तु अग्रे गच्छामः। आकारान्त स्त्रीलिङ्गशब्दाः कीदृशाः शब्दाः? आकारान्त माला, पत्रिका, कन्दरा। यहाँ बहुवचनरूपाणि अत्र प्रदत्तम् अस्ति। मालाः मालाषु। माला मालायां। मालाः मालाषु। नागच्छति। न आगच्छति। भवतः पार्श्वे बालकः न आगच्छति। स तत्रैव तिष्ठुम् इच्छति वा? स बालकः अपि संस्कृतं पठितुम् इच्छति। माला मालाषु मालाहरूमा। मालाषु पुष्पाणि भवन्ति। पुष्पाणि कुत्र भवन्ति? मालाषु पुष्पाणि भवन्ति। समीचीनम्। अस्तु। पत्रिका अपि भवन्ति। उद्याने भवति। मालाषु मम नाम अपि पुष्प। अतः पुष्पाणि पुष्प
विद्यालये विद्यालये अपि भवन्ति। आनयस्यामः तत्पश्चात् मालासु भवति। पुष्प पुष्प कुत्र भवति? पुष्पः विद्यालये भवति। तद् भवान् पुष्पं नास्ति, पुष्पः अस्ति पुष्प अस्ति। अथवा पुष्पम् अस्ति वा? अस्तु अस्तु, मालासु, मालाहरूमा फुल हुन्छ हो, मालासु पुष्पाणि भवन्ति, मालासु सौन्दर्यं भवति, पत्रिका पत्रिकासु, पत्रिकासु किं भवति वदन्ति वा? पत्रिकासु समाचारः पत्रिकासु समाचारं भवति। पत्रिकासु चित्राणि भवन्ति, पत्रिकासु चित्राणि कुत्र भवन्ति? पत्रिकासु भवन्ति। पत्रिकासु पत्रिकाहरूमा, यो सु भनेको चाहिँ हरूमा भन्ने है। पुष्प विद्यालयं सन्ति हुन्छ गुरुदेव, भवति। विद्यालये पुष्पाणि सन्ति इति भवति। पुष्पाणि, पुष्पं पुष्पे पुष्पाणि। पुष्पाणि, पुष्पाणि कुत्र सन्ति? विद्यालये सन्ति। विद्यालयं कि विद्यालय? विद्यालये, विद्यालये विद्यालये, विद्यालयमा समीचीनम्। अथवा विद्यालयेषु शिक्षकाः सन्ति, विद्यालयेषु विद्यालयहरूमा छात्राः सन्ति, समीचीनम्। कन्दरा, गुहा कन्दरा इति जानन्ति? कन्दरा, पर्वतका कन्दराहरूमा इति नेपाली भाषायामपि प्रयोगः भवति। कन्दरासु मुनयः वसन्ति, कन्दरासु मुनयः वसन्ति, गुफा कन्दराहरूमा। कन्दरासु व्याघ्रः तिष्ठति, व्याघ्रः तिष्ठति। कन्दरासु यतः वसन्ति। कन्दरासु यतयः वसन्ति, उत्तमम्। कन्दरासु कूपः निवसति। कन्दरासु कूपः निवसति, का अर्थः तस्य? कूपः इति कपोत कपोत गुरु। कपोतः निवसति, अस्तु, कपोताः निवसन्ति, उत्तमं, समीचीनं। गोष्ठ्यः, राजधानी इकारान्त स्त्रीलिङ्गशब्दाः पश्यामः। राजधानी, राजधान्यौ, राजधान्यः। अब राजधानीषु, राजधानीहरूमा, राजधानीषु नेतारः भवन्ति, राजधानीषु विशालानि भवनानि भवन्ति, राजधानीषु उत्तमाः मार्गाः भवन्ति। राजधानीषु किं किं भवन्ति वदन्ति वा? राजधानीषु नेतानां भ्रष्टाचारं करोति, किमपि न संसदभवनं भवति। राजधानीषु संसदभवनानि भवन्ति अथवा सन्ति। राजधानीषु न्यायालयाः भवन्ति। राजधानीहरूमा किं किं भवन्ति वदन्ति वा? राजधानीषु अस्तु, अभ्यासं कुर्वन्तु, वाक्यरचनां कुर्वन्तु, समीचीनं। चित्रपदकोशं पठन्तु। गोष्ठी, अत्र गोष्ठ्यः इति जानन्ति? गोष्ठी, गोष्ठौ, गोष्ठ्यः, गोष्ठीहरू। गोष्ठीषु, गोष्ठी इति सत्सङ्गः, कीर्तनः। गोष्ठी इति सम्मेलनं, सम्मेलनः। तत्र सत्सङ्गः अपि गोष्ठी भवति। भक्तानां गोष्ठी सत्सङ्गे परिवर्तितं भवति न वा? गोष्ठी इति जनानां सम्मेलनं, सम्मिल्य परस्परं चर्चां कुर्वन्ति, गोष्ठी। गोष्ठीषु, गोष्ठीषु पंडिताः
गोष्ठीषु गोष्ठीहरूमा प्रवचनं भवति। गोष्ठीषु किं भवति वदन्ति वा? गोष्ठीषु विविधानि राजनीतिकविषयं चर्चा क्रियते। गोष्ठीषु विविध राजनीतिकचर्चाः क्रियन्ते। उत्तमम् उत्तमं समीचीनं वाक्यं। गोष्ठीषु अन्यत् किं भवति? गोष्ठीषु कः आगच्छति वदन्ति वा? गोष्ठीषु विविध नीत्यायं भवति। गोष्ठीषु निर्णयाः विचारस्य आदानप्रदानं च भवति। विचारस्य आदानप्रदानं च भवति। गोष्ठीषु करताडनं भवति। गोष्ठीषु किं भवति? करताडनं भवति। करताडनम् इति ताली इति वदन्ति न वा? करताडनम्। अस्तु समीचीनम् उत्तमम्। चालनी। गोष्ठीषु अन्यत् किं भवति? 10 वाक्यानि लिखन्तु। समीचीनम्। एक-एकवटा शब्दको 10-10 वटा वाक्य हजुरहरूले कृपया लिखन्तु इति मम अनुरोधः। तेन भवतां भाषाभ्यासः भवति सम्यक् रूपेण। चालनी, चालन्यौ, चालन्यः। चालनी भनेको यसो छान्ने। तस्य पृष्ठं भवति न वा? गोधूमचूर्णं। गोधूमचूर्णं चालन्याः चालयित्वा वयं रोटिकां कुर्मः। चालनीषु चालनीषु चूर्णं भवति। चालनीषु किं भवति वदन्ति वा? चियाछान्नेलाई चालनी एव। गुरुचूर्णम भनेको पिठो हो। पिठो गोधूमचूर्णम। चूर्णम भनेको पिठो। गोष्ठीसु भनेको यो गोष्ठी छ नि, यो सत्सङ्ग गोष्ठी हुन्छ कि नेताहरूको पनि गोष्ठी हुन्छ? कस्तो खालको गोष्ठी? सबैको गोष्ठी हुन्छ नि, जेको पनि गोष्ठी हुन्छ है। सम्मेलन गोष्ठी भनेको भेला हो। गोष्ठीमा भेला भएर गोष्ठी आदि पूजनम पनि गरिन्छ नि, त्यो पनि गोष्ठी नै हुन्छ हैन गुरु? तद्भिन्नम त्यो गोष्ठी होइन त्यो चाहिँ है। त्यो चाहिँ गोठ पूजा भनेर तद् नेपाल्यां पृथक् भवति। तद् गोपूजनं वक्तुं शक्यते हो। गोपूजनं कुलपूजनम् इति वक्तुं शक्यते। तत्र गोष्ठी नास्ति तत्र। अस्तु अग्रे गच्छामः। चालनीषु रन्ध्राणि भवन्ति। चालनीषु कानि भवन्ति? रन्ध्रम। रन्ध्रम भनेको प्वाल। चालनीषु रन्ध्राणि भवन्ति। अस्तु अग्रे चालनीषु बहुछिद्राणि भवन्ति भन्न पनि मिल्छ गुरु? अत्यन्तै राम्ररी मिल्छ। उत्तमम् उत्कृष्टं वाक्यं। बहुछिद्राणि भवन्ति। समीचीनम्। अस्तु इकारान्त पुल्लिङ्ग शब्दाः। ध्वनयः, ध्वनिः, ध्वनि, ध्वनयः। ध्वनिः इति शब्दः, घण्टानादः ध्वनि भवति न वा? वयं परस्परं भाषणं कुर्मः ध्वनिः इति अवगच्छन्ति? अस्तु ध्वनयः ध्वनिषु। शङ्ख ध्वनिषु किच टाढा भाग्न लाग्यो भने पलायनं कुर्वन्ति। अस्तु शङ्खध्वनिषु। यन्त्रध्वनिषु कोलाहलं भवति। यन्त्रध्वनिषु अशान्तिः भवति। विन्दु विन्दु शब्द। विन्दु विन्दु विन्दवः। विन्दु विन्दु विन्दवः। विन्दु इति थोपा, जलबिन्दु। विन्दुषु विन्दुषु जलकणाः भवन्ति। विन्दुषु किं भवति? जलकणाः भवति। कणाः भवन्ति। निधयः। निधि निधि निधयः। निधि भनेको सम्पत्ति विशेषः। निधि
निधयः निधिषु राज्यस्य अधिकारः अस्ति। निधिषु कस्य अधिकारः अस्ति? राज्यस्य निधि राज्यस्य अधिकारः अस्ति। भवतः निधिषु मम अधिकारः नास्ति। भवतः निधिषु मम अधिकारः न विद्यते। निधिषु गुरु नविद्यते भनेपछि के हो? छैन भनेको नि, नास्ति भनेको है। गुरु नविद्यते। यो हजुर। दोस्रो चाहिँ नि यो बिन्दव भनेको इकारान्तमा पर्यो कि बिन्दु भनेपछि उकारान्तमा पर्यो? उकारान्तमा पर्यो। यो यतापट्टि पसेछ यो उकारान्त शब्द नि। ए त्यही अत्र त सन्दर्भे। हजुर हाँ, हजुर। तत् बिन्दु उकारान्त शब्द। अत्र उकारान्त पुल्लिङ्ग अत्र अस्ति न वा तरु। हो? तरु तरु तरवः गुरुः गुरु गुरवः इव। तरु शब्दस्य अर्थ वृक्षः। तरु तरुः वृक्षः। तरुषु फलानि सन्ति। करतल तरुषु तलभाष हाँ? तरुषु किं किं सन्ति वदन्ति वा? फलानि तरु शब्दस्य अर्थ किं गुरुदेव? तरु शब्दस्य अर्थ वृक्षः। पुष्पाणि सन्ति तरुषु पुष्पाणि सन्ति। तरुषु पुष्पाणि सन्ति। तरु भनेको वृक्ष है। तरुः वृक्षः। अस्तु। तरुषु कपिः निवसन्ति। तरुषु कपयः निवसन्ति। उत्तमम्। अग्रे गच्छामः। तरुषु किं किं भवन्ति? 10 वाक्यानि लिखन्तु। समीचीनं। वेणवः वेणु वेणु वेणवः। वेणु इति कथनेन वंशः बाँस। वेणु भनेको के हो? बाँस। बाँस जानन्ति सर्वे। वेणुषु वेणुषु पक्षिणः तिष्ठन्ति। वेणुषु पक्षिणां निवासः भवति न वा? अन्यत् किं किं भवति वेणुषु? वेणव सर्वत्र लभ्यते। वेणवः सर्वत्र लभ्यन्ते। उत्तमम्। शिशु शिशु शिशव शिशु बालक इति अर्थः। शिशवः शिशुषु शिशवः शिशुषु। शिशुषु स्नेहः आवश्यकः। शिशुषु स्नेहः आवश्यकः। स्नेहः कुत्र आवश्यकः? शिशुषु। स्नेहः आवश्यकः। गुरु यो जुन सप्तमी विभक्तिको बहुवचन छ नि यसमा अब शिशुषु भनेको त शिशुहरूमा अनि उत्तम छ भन्दा कम्पेरिजनको लागि भन्ने कि अरू वाक्य पनि बुझ्न सकिएन यो चाहिँ? अन्यथापि कम्पेरिजनमा मात्रै होइन। शिशुषु रमेश उत्तम इत्यपि वक्तुं शक्यते। तत्र शिशुषु स्नेहः आवश्यकः। बालकहरूमा स्नेहको आवश्यकता छ। हो? शिशुषु अभ्यासः आवश्यकः। अभ्यासस्य आवश्यकता अस्ति। एवं प्रकारेण अन्यानि बहुविधवाक्यानि भवन्ति। तुलनायाम् अपि सप्तमी विभक्तेः प्रयोगं कर्तुं शक्यते। अस्तु। ऋकारान्त पुल्लिङ्ग शब्दानाम् अभ्यासः। ऋकारान्त जगदीश अधिकारी वर्य किमर्थं हस्तोत्तोलनं करोति? किमपि वक्तुम् इच्छति वा? एवं तथा अभूत्। अस्तु। जेत्री शब्द ऋकारान्त पुल्लिङ्ग शब्द। जेत्री शब्द जेता जित्ने वाला भन्ने अर्थ। जयति इति जेता। जेता जेतारौ जेतारः। जेत्रीषु अर्जुनः वीरः। जित्नेहरूमा अर्जुन वीर हो। अस्तु। वक्ता वक्तारौ वक्तारः। वक्त्री शब्द किं भवति? सप्तम्यं। वक्त्रीषु वक्तारः
वक्त्रीषु ज्ञानम् आवश्यकम् न चेत् वक्त्रीषु ज्ञानम् आवश्यकम् नो चेत् कोलाहलं भवति न वा आम् वक्त्रीषु ज्ञानम् आवश्यकम् अस्तु प्रष्टा प्रष्टा प्रष्टारौ प्रष्टारः यः पृच्छति इति प्रष्टा यः प्रश्नः करोति स भवति प्रष्टा प्रष्ट्रीषु किम् आवश्यकं प्रष्ट्रीषु स्पष्टता ऋषि धमला प्रष्ट्रीषु धमला उत्तमः धमला उत्तमः अस्ति वा नास्ति अस्तु प्रष्टिषु मध्ये टीकारामयात्री उत्तमः प्रष्ट्रीषु टीकारामयात्री उत्तमः स उत्तमतया पृच्छति अस्तु वस्तुनि वस्तु भनेको कुनै वस्तु विशेष नेपाल्यामपि वयं प्रयोगं कुर्मः वस्तुषु वस्तूनि वस्तूनि वस्तुषु पुस्तकम् उत्तमम् वस्तुषु अश्रुषु मम अश्रुषु भवतः भाग्यम् अस्ति एवं भवति न वाक्यम् अश्रुषु वेदना आगच्छति अस्तु अश्रुषु भक्तिः प्रवहति अश्रुषु किं प्रवहति भक्तिः प्रवहति प्रेमः प्रवहति अश्रुषु भाव दृश्यन्ते अश्रुषु भावः दृश्यते उत्तमं वाक्यम् अस्तु श्मश्रुषु किं दृश्यते श्मश्रु इति एवं भवति मम श्मश्रवः सन्ति न वा अत्र श्मश्रुषु गुरु दारी होला दारी जुन तैलं भवति श्मश्रुषु किं तैलम् आवश्यकम् श्मश्रुषु तैलम् आवश्यकम् अस्तु एतावत् वयं वाक्यस्तरे यस्य पार्श्वे भवति स जानाति अस्तु इदानीं वयं सप्तमी विभक्तिगत पदानां शब्दानां शब्दस्तरे अभ्यासं कृतवन्तः समीचीनं शब्दानां रूपाणि कीदृशानि भवन्ति तेषां रूपाणां प्रयोगं कथं कुर्मः इति समग्ररूपेण अकारान्त इकारान्त आकारान्त पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग शब्दानां समुच्चयेन साकल्येन एकै ठाउँमा वयम् अभ्यासं कृतवन्तः इदानीं वयं किञ्चित् पृथक्तया अभ्यासं कुर्मः वाक्यस्तरे अभ्यासं कुर्मः समीचीनं यथा सर हामीले किन बहुवचनमा मात्रै गर्यौं यी सबै कुराहरू जस्तै ध्वनवबाट गरियो वस्तुनिबाट गरियो वस्तु एक वचनबाट चाहिँ हुँदैन थियो गुरु किन नहुनु हिजो गरेको हो नि त हामीले यहाँ कृतवन्तः स्मरन्ति हिजो मेरो अलिकति त्यस्तै पर्यो त्यो भएको कुरा छ कक्षा अस्तु यहाँ वयं कृतवन्तः इदानीं वाक्यस्तरे अभ्यासं कुर्मः कसैले बोलाउँदै हुनुहुन्छ प्रमीश बराल वदति किमपि सर यो अहिले सरले 8 वटा क्याटेगोरीहरू पढाउनु भयो हैन अकारान्त यो पुल्लिङ्ग अकारान्त नपुंसकलिङ्ग लगायत हैन यो क्याटेगोरीलाई कसरी एकचोटि रिपिट गरिदिनु सर कसरी अकारान्तमा पर्यो कसरी चाहिँ इकारान्तमा पर्यो यसो हेर्दाखेरि यो एक वचन पनि अकारान्त देखिन्छ बहुवचनमा देखिन्छ कोही हुन्छ कता हो त्यो बुझिएन सर तपाईको बीचमा क्रम टुटे जस्तो परिवेश देखियो है अस्तु तर्हि यहाँ के छ भने यहाँनेरि बहुवचनको रूप दिएको छ कटः इति तत्र कटः यो पुल्लिङ्ग शब्द हो रामः भने जस्तो हो अनि रामः रामौ रामाः भने जस्तो कटः कटौ कटाः कटहरू
ग्रामाः गाउँहरू, मेघाः बादलहरू इति अत्र अस्ति, यहाँ छ। अब त्यसलाई हामीले कटहरुमा भन्नु पर्यो भने चाहिँ कटाहको कटेषु, कटहरुमा, ग्रामाहको ग्रामेषु, मेघाः मेघेषु, मेघहरुमा यसरी रूप हुन्छ भनेर हामीले अभ्यास गर्छौं। त्यसैगरी अब अकारान्त नपुंसक लिङ्ग शब्द जस्तो क्षेत्रम, पत्रम, पुष्पम, अन्तिममा म अथवा अम उच्चारण आउने नपुंसक लिङ्ग शब्दहरूको क्षेत्रम, क्षेत्रे, क्षेत्राणि, यहाँ बहुवचन रूप दिएको छ। क्षेत्राणि, सस्यानि, मन्दिराणि, क्षेत्रहरू, बालीहरू, मन्दिरहरू। स्पष्ट? क्षेत्रहरूमा भन्नुपर्दा क्षेत्रेषु हुन्छ है। अब यहाँ कटाह र क्षेत्राणीको कटेषु, क्षेत्रेषु उस्तै रूप देखिन्छ सप्तमीमा। यद्यपि प्रथमा विभक्तिमा भिन्न रूप भए पनि सप्तमीमा के देखिन्छ? क्षेत्राणि क्षेत्रेषु, क्षेत्रहरूमा, सस्यानि सस्येषु, मन्दिराणि मन्दिरेषु, मन्दिरहरूमा भनेको है। त्यसैगरी आकारान्त शब्द जस्तो रमा है शब्द हामीले पढ्यौं नि त अगाडि, लता इत्यादि। अब यसको बहुवचनमा माला, पुल्लिङ्ग स्त्रीलिङ्ग, आकारान्त स्त्रीलिङ्ग माला, माले, मालाः, माला एउटा माला, माले दुईटा माला, मालाः धेरै मालाहरू। अब यसको सप्तमीमा अथवा मालाहरूमा भन्नुपर्दा चाहिँ मालायाम, मालयोः, हिजो हामीले पढ्यौं मालाषु, मालाहरूमा, पत्रिकाः, पत्रिकाहरू, पत्रिकाषु, पत्रिकाहरूमा, कन्दराः, कन्दराहरू, कन्दराषु, कन्दराहरूमा। सुले चाहिँ मा भन्ने अर्थ हाम्रो बोक्दैछ बहुवचन है। त्यसैगरी इकारान्त, दीर्घ इकारान्त स्त्रीलिङ्ग शब्द छ राजधानी, राजधानी, गोष्ठी, चालनी, नदी, बेलनी, लेखनी इत्यादि शब्दहरू छन्। त्यसको प्रथमामा राजधानी, राजधान्यौ, राजधान्यः, राजधानीहरू भयो यो। गोष्ठी, गोष्ठ्यः, गोष्ठीहरू, चालन्यः, चालनीहरू। अब सप्तमीमा राजधानीषु, मूल शब्दमा सु लगाइदिने हो। राजधानीषु, राजधानीहरूमा, गोष्ठीषु, गोष्ठीहरूमा, चालनीषु, चालनीहरूमा, यसरी। त्यसै गरेर इकारान्त पुल्लिङ्ग भनेपछि हाम्रो ध्वनि शब्द हो। ध्वनि, ध्वनि, ध्वनयः हो, ध्वनयः, निधयः। यो बिन्दु शब्द चाहिँ हाम्रो यताको यतापट्टि भएछ है, उकारान्त हो तर रूप उस्तै हुन्छ। अनि ध्वनिषु, ध्वनिहरूमा, बिन्दुषु, बिन्दुहरूमा, निधिषु, निधुहरूमा, निधिहरूमा। त्यसै गरेर तरु, तरुषु, वेणु, वेणुषु, शिशु, शिशुषु एवं रूपाणि भवन्ति। अब ऋकारान्त पुल्लिङ्ग शब्द जेत्री शब्द, त्यसको जेता, जेतारौ, जेतारः, पिता, पितरौ, पितरः, पितृ शब्द। ऋकारान्त शब्दको हामीले अस्ति अभ्यास गरेका छौँ अगाडि नै। पिता, पितरौ, पितरः, जेता, जेतारौ, जेतारः भने जस्तै। जेत्री शब्द हो, मूल शब्द के हो? जेत्री, वक्त्री, प्रष्ट्री, पितृ। मूल शब्दमा सु लगाउने। जेत्रीषु, वक्त्रीषु, प्रष्ट्रीषु, पितृषु, तिनीहरूमा भन्दाखेरि शब्दको मूलमै सु गरिदिने है। जेत्रीषु, वक्त्रीषु, वक्ताहरूमा, प्रष्ट्रीषु, प्रष्टाहरूमा। एवं प्रकारेण वस्तुषु, वस्तु, वस्तुनि, वस्तूनि, अश्रु, अश्रुणि, अश्रुणि, श्मश्रु, श्मश्रुणि, श्मश्रुणि नपुंसक लिङ्ग उकारान्त शब्दहरू हो। यो पनि शब्दको मूलमा हामीले सु प्रयोग गर्दा बहुवचन हुन्छ। तिनीहरूमा भन्ने अर्थ हुन्छ। वस्तुषु, अश्रुषु, श्मश्रुषु, श्मश्रुहरूमा। इदानीं वाक्यस्तरे वयम् अभ्यासं कुर्मः। आवरणे विद्यमानस्य शब्दस्य, आवरणे अत्र आवरणमा जुन शब्द छ हाम्रो पुट्टिम, ललाट, उलुघ
उलुखलम शब्दस्य सप्तमी विभक्ति रूपेण रिक्त स्थानानि पूरयन्तु सप्तमी विभक्ति रूपेण रिक्त स्थानानि पूरयन्तु। अब यिनीहरूको रूप हामीले यहाँ प्रथमाको रूप दिएको छ कुट्टिमः ललाटः उलुखलम। अत्र यसको सप्तमी रूप बनाउँदै हजुरहरूले वाक्यमा प्रयोग गर्नुपर्छ। जस्तै सन्यासी कुट्टिमः कुट्टिमे कटम प्रसारयति। कुट्टिम भनेको भुइँ, कुट्टिमः भुइँ। चित्रपदकोशम दृष्टवन्तः त्यसमा छ है, कुट्टिमः भुइँ। ललाटः जानन्ति, उलुखलम ओखली उलुखले। देहली भनेको दैलोको ठेलो हो, न भित्र न बाहिर, जुन बीच हुन्छ नि त्यसलाई भनिन्छ देहली, दैलाको ठेलो। गिरी पर्वत, पादौ दुईटा खुट्टा, पादौ। पंक्तिः लस्कर, भूमिः जानन्ति, मुष्टिः एवं छदिः छानु। तिरुपतिः भगवतः नाम हो। वापी पूर्वं या उक्तवन्तः, वापी तलाउ तडागः। इक्षुः उखु। पुराणानि जानन्ति, मूर्तिः शास्त्राणि, गुफाहरू। पुरी स्थान विशेषः। जानुनी, अत्र जानु भनेको घुँडो, जानु भनेको के हो, घुँडा। वृक्षाः जानन्ति, शाखाः जानन्ति, गगनं जानन्ति, गगनम आकाशः। क्षेत्राणि खेतहरू, पात्राणि पातहरू, पाणिः हात, पर्वताः पर्वतहरू। अत्र प्रथम एकवचन द्विवचन बहुवचन सर्वविधमपि अत्र अस्ति। एतेषाम् उचित प्रयोगं कृत्वा भवन्तः वाक्यानि वदन्तु क्रमेण। समीचीनं? क्रमेण एकः जनः एकं वाक्यं वदति, अनन्तरं ध्वनियन्त्रं स्थगयति, माइक अफ गरेर सबै वाक्य बोल्दै जाने, सबै वाक्य लेख्दै जाने। टिप्पणी पुस्तिकायामपि लिखन्तु, वदन्तु अपि। इदानीम् एकं वाक्यं वदन्तु। समीचीनम्? अस्तु। सन्यासी कुट्टिमे कटं प्रसारयति। जनाः तिलकं धरन्ति। जनाः कुत्र तिलकं धरन्ति? वदन्तु। ललाटे तिलकं धरन्ति। जना पूर्णं वाक्यं वदन्तु। जनाः ललाटेषु तिलकं धरन्ति। ललाटेषु अपि भवति। ललाटः एकवचनं, ललाटे एकवचनं हो। अस्तु। ललाटाः भवो भने ललाटेषु गर्ने है। अत्र वचन परिवर्तनमपि अस्ति। अस्तु, वदन्तु। गृहिणी कुत्र उपस्करं कुट्टयति? गृहिणी उलुखले उपस्करं कुट्टयति। गृहिणी उलुखले। वनं वने हुँदैन, वनमे हुन्छ त। चित्रम चित्रे, पत्रम पत्रे, उलुखलम उलुखले। अस्तु। गृहिणी कुत्र उपस्करं कुट्टयति? गृहिणी उलुखले उपस्करं कुट्टयति। उलुखलम जानन्ति? ओखली इति वदन्ति किल? उपस्करम भनेको मसला, मर मसलाहरू, रोटी पकाउन इत्यादि। अस्तु। सर्वे उत्सव समये कुत्र रङ्गवल्लीं रचयन्ति? वदन्तु। चतुर्थ वाक्य। देहलीषु सर्वे उत्सव समये देहलीषु रङ्गवल्ली रचयन्ति। देहली सप्तम्यां किं रूपं? नदी नद्यां। देहलीमा। तपाईहरु नझुकिनु न। यहाँ एक वचन छ भने एकै वचन बनाउने, दुई वचन छ दुई वचन बनाउने, पुराणानि बहुवचन छ बहुवचनै बनाउने है। देहली देहल्यां, देहल्याः छ भने चाहिँ देहलीषु गर्ने, यस्तो नझुकिनु है। अस्तु।
गङ्गोत्री कुत्र अस्ति? गुरौ पञ्चमवाक्यं गङ्गोत्री कुत्र अस्ति? पूर्णं वाक्यं वदतु। गिरौ गिरौ गिरो पूर्णं वाक्यं वदन्तु। गिरौ इति एकपदं यत् मात्रं न, वाक्यं। गङ्गोत्री गिरौ अस्ति। गङ्गोत्री गिरौ अस्ति। अग्रे वदन्तु। सर्प कुत्र दशति? सर्पः पादौ पादयो दशति। पादयो दशति। उत्तमं। सर्पः पादयोः दशति। उत्तमं। द्विवचनं। पादे पादयोः पादेषु। उत्तमं। छात्राः कुत्र नृत्यन्ति? छात्राः पङ्क्तये नृत्यन्ति। पङ्क्तिः पङ्क्तये इकारान्तस्य पङ्क्तय किं रूपं? पङ्क्त्यां पङ्क्त्यां पङ्क्त्यां। छात्राः पङ्क्त्याम् अथवा पङ्क्तौ नृत्यन्ति। छात्राः पङ्क्त्यां पङ्क्तिमा नृत्यन्ति। जलं कुत्र स्रवति? जलं भूमिं स्रवति। भूमिं भवति वा रूपं? भूम्यां जलं पूर्णं वाक्यं वदन्तु। जलं भूम्यां स्रवति। जलं भूम्यां स्रवति। भूम्यां भूमिमा स्रवति वग्दछ। स्रवति वग्दछ। जलं भूम्यां स्रवति। उत्तमं। बाला कुत्र नाणके स्थापयति? बाला मुष्टे वदन्तु। बाला कुत्र नाणके स्थापयति? वदन्तु। बाला मुष्ट्यां नाणके स्थापयति। बाला मुष्ट्यां नाणके स्थापयति। नाणक भनेको ढक्की पैसा, डल्लर पैसा। एवं कृत्वा बाला किं करोति? अत्र नाणके स्थापयति। समीचीनं। धान्यं कुत्र शुष्यति? धान्यं सद्यां शुष्यति। शुष्यति शुक्तछ। धान्यं सद्यां शुष्यति। छत्मा धान शुक्तछ इति अर्थः। अस्तु। वेङ्कटेशः कुत्र अस्ति? वेङ्कटेशः तिरुपत्याम् अस्ति। तिरुपतौ अस्ति। वेङ्कटेशः तिरुपतौ अथवा तिरुपत्याम् अस्ति। इकारान्त पुल्लिङ्गरूप। तिरुपति तिरुपतौ अस्ति। हंसाः कुत्र तरन्ति? वापि। वदन्तु। वाप्यां। पूर्णं वाक्यं। हंसाः वाप्यां तरन्ति। रोशन् मिश्रा एव वदति, अन्ये न वदन्ति। इदानीं रोशनः मैक् आफ् कृत्वा वदति, अन्ये वदन्ति। समीचीनम्। हंसाः वाप्यां तरन्ति। रसः कुत्र भवति? इक्षु। वदन्तु। रसः कुत्र भवति? रसः कुत्र भवति? का वदति? रसः इक्षुयां भवति। इक्षु शब्दस्य इक्ष्वां भवति वा? इक्ष्वां। गुरु गुरु किं भवति? गुरुः गुरौ। प्रभु प्रभौ। इक्षुः इक्षौ इक्षौ। इक्षौ गुणो तथा देहे।
पश्यात्मानं विवेकिनः इक्षौ भवति। समीचीनं। रसः कुत्र भवति? रसः इक्षौ भवति। इच्छुको अर्थ के रहेछ गुरुदेव? इक्षु भनेको उखु उखु हो। श्रीमद्भागवते इक्षुणामपि मध्यान्तं शर्करा व्याप्य तिष्ठति। उखुको भित्र पनि चिनी लुकेर बसेको हुन्छ। रस फलं भवति। रसः फलं भवति वा? अस्तु। कथा कुत्र सन्ति? कथाः कुत्र सन्ति? पुराणेषु सन्ति। कथाः पुराणेषु सन्ति। कथाहरू पुराणहरूमा छन्। कथाः पुराणेषु सन्ति। सौन्दर्यं कुत्र अस्ति? सौन्दर्यं मूर्त्याम् अस्ति। सौन्दर्यं मूर्त्याम् अस्ति। वैज्ञानिकांशाः कुत्र उल्लिखिताः सन्ति? वैज्ञानिकांशाहरू भनेको वैज्ञानिकांशाः शास्त्राणि उल्लिखिता सन्ति। शास्त्राणि सप्तम्यं किं भवति? शास्त्रे। वैज्ञानिकांशाः शास्त्रेषु उल्लिखिताः सन्ति। अस्तु। सिंहाः कुत्र वसन्ति? सिंहाः कुत्र वसन्ति? वदन्ति वा? सिंहाः कुत्र वसन्ति? सिंहाः गुहेषु वसन्ति। गुहासु। सिंहः गुहासु वसन्ति। सिंहः गुहासु वसन्ति। वसन्ति। समीचीनम्, उत्तमम्। गुहा गुहासु, माला मालासु। खूब अभ्यास गर्नुपर्छ है हजुरहरूले। वाक्य एकदम रचना गर्नु होला। कक्षायां पठन्ति पुनः शयनं कुर्वन्ति प्रातः उत्थाय कार्यालयं गच्छन्ति। दिवसे प्रातःकाले यदा यदा समयः भवति तदा किञ्चित् पठन्तु। समीचीनं। जङ्गमवाण्यं पठन्तु। अस्तु। अष्टादश वाक्यं पश्यामः। जगन्नाथ मन्दिरं कुत्र अस्ति? जगन्नाथ मन्दिरं पुर्याम् अस्ति। पुर्यां। नदी नद्यां। जगन्नाथ मन्दिरं पुर्याम् अस्ति। पुर्यां पुरीमा। नदी नद्यां। समीचीनं। राजधानी राजधान्यां। पुर्याम्। उत्तमम्। धावकस्य कुत्र व्रणः अभवत्? धावकस्य जानुन्यां व्रणः अभवत्। जानुनी तत्र अस्ति। जानुन्योः व्रणः अभवत्। जानुन्यो दुईटै घुँडामा नि व्रणः अभवत्। व्रणः घाउ। व्रणः अभवत्। धावकस्य धावकः धावनं करोति किल स पतति मार्गे। मार्गे कङ्कणाः भवन्ति न वा? तत्र जानुः तत्र कङ्कणैः सह घर्षितं भवति चेत् व्रणः उत्पद्यते। व्रणः भवति। वानराः कुत्र उत्पतन्ति? उत्पतन्ति उप्रिनु। वानराः कुत्र उत्पतन्ति? वदन्तु। अत्र वानराः कुत्र उत्पतन्ति? वानराः वृक्षेषु उत्पतन्ति। कुत्र उत्पतन्ति?
वृक्षेषु वृक्षेषु उत्पतन्ते समीचीनम् अस्तु पक्षिणः कुत्र उपविशन्ति शाखायां शाखायां विशन्ति शाखाः बहुवचनमस्ति शाखायां वा शाखासु शाखासु शाखाहरूमा पक्षिणः कुत्र उपविशन्ति शाखासु शाखासु उपविशन्ति पक्षिणः शाखासु उपविशन्ति उत्तमम् विमानानि कुत्र सञ्चरन्ति विमानानि गगनेषु गगनेषु सञ्चरन्ति विमानानि गगने सञ्चरन्ति गगने कृषकाः कुत्र कर्षन्ति क्षेत्राणि क्षेत्रेषु क्षेत्रेषु कृषकाः कृषकाः क्षेत्रेषु कर्षन्ति सेवकः वर्षन्ति भनेको हजुर कर्षन्ति खन्नु खञ्जोत गर्नु इति समीचीनम् अस्तु सेवकः जलं कुत्र पातयति पात्रेषु जलं पात्रेषु पात्रेषु सेवकः जलं पात्रेषु पात्रहरूमा पातयति झार्दछ है बालकः कुत्र चुटति पाणिः पाणिः भनेको हात पाणी भनेको के हो पानी हात पानी इति वामे पाणौ मसृणकवलं तत्फलान्यङ्गीषु भागवते पाणौ पाणौ भगवान को के रहेछ वामे पाणौ देव्रे हातमा वामे पाणौ मसृणकवलं तत्फलान्यङ्गुलीषु अङ्गुलीमा चाहिँ यस्तो फलका अचारहरू रहेछन् अरे क्या अम्लामा अचार अनि यहाँ चाहिँ घाँस यो खाँदै यहाँबाट अम्लो पनि खाँदै इति भगवत लीलां वीक्ष्य ब्रह्मा आश्चर्यचकितः भवति अस्माकं विष्णुः इव एतादृशं लीलां करोति वा एतादृशीं लीलां करोति वा अथवा कश्चित् भिन्नः अस्ति इति स चिन्तयति अस्तु सैनिकाः कुत्र गच्छन्ति वदन्तु सैनिकाः कुत्र गच्छन्ति पर्वताः इति पर्वतेषु पर्वतेषु गच्छन्ति सैनिकाः पर्वतेषु गच्छन्ति समीचीनम् अस्तु पर्वत शब्दस्य अर्थः शैल अपि भवति कपि भवति माणिक्यं मोतिकं वदति शैल सुभाषितम् समय जातः यो अझै पछिल्लो अर्कोमा पनि अलि सिकाउनु पर्छ अलि अझै दिमागमा नआउँछ हो शैले शैले न माणिक्यम अभ्यास गर्नुपर्छ है खुब यति पढेपछि अब यो सबैलाई दोहोर्याउने लेख्ने एउटाबाट 20वटा वाक्य बनाउने काम गर्नुपर्छ हजुरहरूले है कक्षामा मात्रै गरेर हुँदैन घोर अभ्यास गर्नुपर्छ अभ्यासं कृत्वा गृहकार्याणि दर्शयन्तु शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे सप्तमी गजः गजे शैलं शैले साधवो न हि सर्वत्र चन्दनं न वने वने इति सुभाषितम् शैले शैले न माणिक्यं मौक्तिके न गजे गजे साधवो हि सर्वत्र चन्दनं न वने
शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे साधवो न हि साधवो न हि सर्वत्र चन्दनं न वने वने शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे साधवो न हि सर्वत्र चन्दनं न वने वने शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे साधवो न हि सर्वत्र चन्दनं न वने वने। भाषार्थं लिखामि। भाषार्थः पलायनं करोति। शैले शैले प्रत्येक पहाडमा वनमा हुँदैन, साधु जाँदै हुँदैन। माणिक्यम न मणि रत्न आवै पाइन्न गजे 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 प्रत्येक लत्तीमा न मौक्तिकम मौक्तिक भनेको नि सुगन्धित द्रव्य। गजमा नि गजको यस्तो दिमागमा चाहिँ कोही कोहीमा गज मौक्तिकम हुन्छ अरे, एकदम सुगन्ध आउने द्रव्य, कस्तुरी मृगको कस्तुरी जस्तो नि। तर त्यो सबै गजमा हुँदैन अरे। गजे गजे प्रत्येक हात्तीमा न मौक्तिकम मौक्तिक सुगन्धिक द्रव्यम मौक्तिकम हुँदैन हुँदैन पाइन्न। तद्गजे वने वने गजे प्रत्येक वनमा वने वने न चन्दनम चन्दन पाइन्न। त्यसै गरी साधवो अपि सर्वत्र न विद्यते। साधवः साधुजन साधवः साधुजन पनि नहि सर्वत्र सबैतिर हुँदैनन्। अतः सबैतिर एकै जस्तो आश राख्नुहुन्न। स्थानानुसारं भेदः भवति इति तात्पर्यं। सर्वत्र एवं एवं भवति, तत्र एतादृशाः जनाः सन्ति, अत्र एतादृशाः जनाः सन्ति इति कृत्वा वयं सर्वत्र आकाङ्क्षां न कुर्मः। सबैतिर कोहीले संस्कृत पढेर के गर्नु भन्ने धुर्त पनि छन् नि त, नवा? किमर्थं संस्कृतं पठन्ति इति पण्डिताः पुरोहिताः पठन्ति इति वदन्ति, तत्र धूर्ताः अपि सन्ति लोके। सर्वे संस्कृतं पठामः, संस्कृतम् अस्माकं मातृभाषा, संस्कृतं पठित्वा वयं शास्त्राणि पठामः, अस्माकं जीवनं धन्यं कुर्मः इति सर्वे न वदन्ति, न वा? विरोधिनः अपि सन्ति। अतः कतिपयः विरोधिनः भवन्ति चेत् चिन्ता मास्तु, तस्य समर्थकाः अपि भवन्ति। अतः सजातीयजनैः सह भवन्तः तिष्ठन्तु।
येन सह भवतः विचारस्य साम्यं भवति, भवतः विचारः मिलति, तेन जनेन सह एव भवान् मित्रतां करोतु। समीचीनम्। अनन्तरं भवतः जीवनं कल्याणमयम् आनन्ददायकं भगवन्मयं सत्सङ्गमयं च भविष्यति। अतः सर्वत्र माणिक्यं न भवति, सर्वत्र मौक्तिकं न भवति, न वा? सर्वत्र चन्दनं बने बने सर्वत्र बने चन्दनं भवति वा? सबै जङ्गलमा चन्दन हुन्छ र? यत्र कुत्र भवति, कहीँ कहीँ हुन्छ। तथैव सर्वत्र उत्तमाः जनाः साधवः अपि न भवन्ति। छैनन् भन्दैमा रुने होइन, स्वयं भवान् साधु भवतु। भवान् साधु भवति चेत् तत्र साधवः भवन्ति। आफू चाहिँ नहुने अनि यहाँ साधु भएनन्, राम्रा मान्छे भएनन्, ती कोलाहलं नकुर्मः। भवान् एव उत्तमः जनः भवतु, भवान् एव साधु पुरुषः भवतु इति अस्य श्लोकस्य तात्पर्यम्। समीचीनम्। अस्तु, अहं त्रिवारं वदामि, भवन्तः अनन्तरं वदिष्यन्ति। समीचीनम्। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। अस्तु, वदन्ति वा? भवन्तः वदन्तु इदानीम्, अहं शृणोमि। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। वदन्तु। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे, साधवो न हि सर्वत्र चन्दनं न वने वने।
अस्तु अन्ये वदन्तु। शैले शैलेन माणिक्यं मौक्तिकं न गजे गजे साधवो न हि सर्वत्र चन्दनं न वने वने। गतवन्तः वा सर्वे? अस्तु, भवतां सर्वेषां कल्याणं भवतु। आलस्यं न कुर्वन्तु, अभ्यासः कर्तव्यः। वाक्यलेखनं पूर्वपत्रपाठानां निरन्तरं पठनं च भवन्तः नितरां कुर्वन्तु। तत्रैव भवतां कल्याणम्, अस्माकं कल्याणमस्ति, संस्कृतस्य च कल्याणं विद्यते। अस्तु, शुभरात्रि। जयतु संस्कृतं, जयतु नेपालदेशः, जयतु प्राणनाथः। रामप्रसाद किमपि वदति वा? होइन गुरु, अरू कसैको आवाज आएको छैन। नमो नमो गुरु, शुभरात्रि। नमो नमो, शुभरात्रि गुरु। गुरु राधे राधे। नमो नमो गुरुदेव, शुभरात्रि।